अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवान् अहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत एवं परम्परा इमं राजर्षयो विदुः सकालेनेह महता योगो नष्टः परं तपः स एवायं मया देद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सदा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां प्रमादौ प्रोक्तवानिति श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन दान्यहं वेद सर्वाणि न त्वं व्येत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देह पुनर्जन्म नैति मामेति सुवर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं मम मत्मानुवर्तन्ते रहस्यम्।